श्रीगुरुभ्यो नमः। नवंबर मासस्य 25 दिनाङ्के कञ्चन विषयमहं ज्ञातवान्। स च विषयः भवद्भ्योऽपि निवेदनीयः इति धिया इदं चलचित्रस्य मुद्रणं कुर्वन्नस्मि। तत्र नवंबर मासस्य 25 दिनाङ्के श्रीरामजन्मभूमौ राममन्दिरस्य उपरि ध्वजारोपणं कृतवन्तः। तस्मिंश्च कार्यक्रमे अस्माकं सम्मान्याः भारतीयप्रधानमन्त्रीमहोदयाः श्रीनरेन्द्रमोदीमहाशयाः भागमगृह्णन् इति वयं जानीमः। सः कार्यक्रमः ध्वजारोपणविषये कथं मया ज्ञातः इति एनं विषयम् अहं निवेदयितुम् इच्छामि। तत्र नवंबर मासस्य 25 दिनाङ्के यस्मिन् दिनाङ्के ध्वजारोपणकार्यक्रमः प्रचलन् आसीत् तस्मिन्नेव दिने पुष्करक्षेत्रे श्री सत्सङ्गः इति श्रीकृष्णप्रेमिस्वामिपादानां भक्तैः भागवतैः प्रचाल्यमानः कश्चन भागवतसप्ताहकार्यक्रमः प्रचलन् आसीत्। तत्र उदयास्तमनभागवतपारायणक्रमः इति वर्तते। तदङ्गत्वेन श्रीमद्भागवतस्य प्रवचनं कुर्वन्तः डाक्टर् रङ्गन्जी महाशयाः, ये च कृष्णप्रेमिस्वामिपादानामेव कनिष्ठ आत्मजाः भवन्ति। रङ्गन्जी महाशयानां प्रवचनानि अहं बहोः कालात् अनुयायी भवामि। भवन्तः यदि तमिळ्भाषाभिज्ञाः भवन्ति तर्हि अत्यन्तं भाग्यशीलाः इति कथयितुमिच्छामि। यतोहि रङ्गन्जी महाशयानां प्रवचनानि प्रायेण तमिळ्भाषायां भवन्ति, क्वचित् आङ्ग्लभाषायामपि भवन्ति, यदा कदाचित् संस्कृतभाषायामपि ते प्रवचनानि कुर्वन्ति। ते प्रवचनं कुर्वन्तः एनं विषयं निवेदितवन्तः। तेन सह ये ते महाशयाः यान् विषयान् निवेदितवन्तः ते विषयाः भवद्भ्योऽपि ज्ञापनीयाः इति धिया अहं कुर्वन्नस्मि। तत्र रङ्गन्जी महाशयैः उक्तं, तत्र ध्वजे श्रीरामलल्ला मन्दिरस्य उपरि यः ध्वजः आरोपितः वर्तते तत्र ध्वजे वयं पश्यामः चेत् सूर्यस्य चिह्नं वर्तते। श्रीरामचन्द्रश्च सूर्यवंशसमुत्पन्नः, सूर्यवंशस्यैव राजा इत्यतः सूर्यस्य चिह्नं मध्ये ओङ्कारमुद्रितं वयं ध्वजे द्रष्टुं शक्नुमः एकं। तेन सह कोविदारवृक्षस्यापि मुद्रणं ध्वजे कृतं वर्तते इति वयं पश्यामः। कोऽयं कोविदारवृक्षाख्यः पदार्थः इति ते किञ्चित् निवेदितवन्तः। सः विषयः अति स्वारस्यपूर्णः वर्तते। कोविदारवृक्षः कुत्र उल्लिखितः इत्युक्तौ श्रीमद्वाल्मीकिरामायणग्रन्थे उल्लिखितः, ग्रन्थान्तरे रामायणान्तरे वा कुत्रापि कोविदारवृक्षस्य उल्लेखः नास्त्येव इति ललितमिश्रा इति महाशयः बोटानिस्ट् इति उच्यते। बोटानिस्ट् इत्यस्य कः शब्दः प्रयोक्तव्यः इति अहं न जानामि, भवन्तः जानन्ति चेत् कमेण्ट् मध्ये निवेदयन्तु। सः कुत्रापि कोविदारवृक्षस्य उल्लेखः नास्त्येव इति उक्तवान् अस्ति इति ज्ञातं। तत्र कारणं किं स्यात् इति विचार्यमाणे सः वृक्षः अभावप्रतियोगी जातः इत्येव अस्माभिः मन्तव्यं। कुतः कोविदारवृक्षाख्यः वृक्षः नास्त्येव इदानीं लोके इति अस्यां परिस्थितौ ग्रन्थान्तरे तेनैव कारणेन सः कुत्रापि न उल्लिखितः इत्यपि स्यात् इति। तत्र कथञ्चित् अन्वेषणं गवेषणं कृत्वा हरिवंशपुराणे कोविदारवृक्षो नाम कः इति ज्ञानं सम्पादितं। तत्र उच्यते कोविदारवृक्षः मन्दारपारिजातवृक्षयोः अवान्तरजातिविशेषः इति एनं विषयं परिज्ञाय बहु अन्वयव्यतिरेकं कृत्वा, अन्वयव्यतिरेकम् इति शब्देन अहं एक्स्पेरिमेण्ट् वदामि, तत्र वैज्ञानिकैः अन्वयव्यतिरेकपूर्वकं सः सङ्करजातिविशेषः कोविदाराख्यः वृक्षः इदानीम् उत्पादितः। इदानीं कोविदारवृक्षः अभावप्रतियोगी न। अयोध्यायां मन्दिरं परितः वृक्षस्य संस्थापनं कृतवन्तः वर्तन्ते। कथञ्चित् नाम कोविदारवृक्षस्य सम्पादनं कृत्वा इदानीं सः वृक्षः इदानीम् अस्माभिः सह वर्तते। तत्र कः
स्वारस्यपूर्णः विषयः मया वक्तव्यत्वेन अभिमतः इत्युक्तौ अयं कोविदारवृक्षस्य उल्लेखः कुत्रापि ग्रन्थान्तरे वाल्मीकिरामायणात् रिक्ते नास्ति इति ज्ञातं किल। तत् विषये वदामि। तत्र श्रीकृष्णप्रेमिस्वामिपादैः विरचितः जानकीविजयाख्यः महाकाव्यग्रन्थः कश्चन विराजते, यत्र कृष्णप्रेमिस्वामिपादैः कोविदारवृक्षः उल्लिखितः वर्तते। तत्र कम्बरामायणादिषु रामायणान्तरेषु कुत्रापि कोविदारवृक्षस्य उल्लेखः नास्ति। यद्यपि तथापि अस्माकं कण्टेम्पररी इति उच्यते खलु, अर्वाचीन कविशिखामणयः परमपूज्याः प्रातस्मरणीयाः श्रीकृष्णप्रेमिस्वामिपादाः एतद् कोविदारवृक्षस्य विषये लिखितवन्तः। तं श्लोकं पठामि। तद्भाति रामभवनं रमणीयरत्नभ्राजद्हिरण्यकलशाढ्यविमानयुक्तं यस्मिन् ध्वजश्चलति शत्रुमुखे चपेटदायीव निर्जितसुरद्रुमकोविदारः इति। रामभवनस्य वर्णनं। तत्र यस्मिन् भवने ध्वजः चलति शत्रुमुखे चपेटदायीव, अत्र शत्रवः प्रविशन्ति चेत् तेषां मुखे चपेटिकां ददाति इव। नाम ध्वजः इतस्ततः चलन् किं सूचयति, शत्रवः यदि प्रविशन्ति चपेटिका लभ्यते इति इव सः ध्वजविशेषः विराजते इति वर्णयन्तः निर्जितसुरद्रुमकोविदारः। सुरद्रुमः कल्पतरुः, तदपेक्षया उत्कृष्टः अयं वृक्षविशेषः कोविदाराख्यः इति उल्लेखः अत्र कृतः वर्तते। एनं विषयं वदन्तः श्रीरङ्गन्जी महाशयाः एकमुक्तवन्तः, तत् शत्रूणां चपेटदायीव ध्वजः यद्यपि विराजते तथापि भागवतानां भक्तानां स्वागतीकुर्वन्निव स एव ध्वजविशेषः राराजते इति ते निवेदितवन्तः। तथा च अयं महत्त्वपूर्णः कश्चन विषयः अस्माकं समकाले प्रचलन् वर्तते इति अहं विभावयामि। किम् इत्युक्तौ, रामजन्मभूमौ रामलल्ला मन्दिरं निर्मितम् एकं, तत्र ध्वजारोपणकार्यक्रमः कश्चन सञ्चालितः, अति सन्तोषकरः विषयः एव। तत्रापि तस्मिन् ध्वजे चिह्नरूपेण यः वृक्षः संस्थाप्यते, यश्च वृक्षः अभावप्रतियोगी एव सञ्जातः, तथापि अत्यन्तं गवेषणपूर्वकं ग्रन्थान्तरपरिशीलनेन मन्दारपारिजातयोः सङ्करजातिविशेषः इति ज्ञात्वा पुनः उज्जीवितः सः वृक्षः ध्वजे च पुनः मुद्रितः इदानीम् आरोपितः इति अयं विषयः अत्यन्तम् आश्चर्यप्रदः मम आसीत्। भवतामपि सः विषयः आश्चर्यप्रदः आसीद्वा इति भवन्तः कमेण्ट् सेक्षन् मध्ये निवेदयन्तु इति प्रार्थनां कुर्वन् अहम् एतद् वीडियो उपसंहरामि। नमस्काराः।